ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। श्रीमद्भागवतमहापुराणं प्रथमस्कन्धः अष्टादशोऽध्यायः। 18வது अध्यायं परीक्षित् पेट्र शापम्। सूत उवाच यो वै द्रौण्यस्त्रविप्लुष्टो न मातुरुदरे मृतः अनुग्रहाद् भगवतः कृष्णस्याद्भुतकर्मणः ब्रह्मकोपोत्थिताद्यस्तु दक्षकात् प्राणविप्लवात् न सम्मुमोहोरुभयाद् भगवत्यर्पिताशयः उत्सृज्य सर्वतः सङ्गं विज्ञाताजितसंस्थितिः वैयासकेर्जहौ शिष्यो गङ्गायां स्वं कलेवरं नोत्तमश्लोकवार्तानां जुषतां तत्कथामृतं स्यात् सम्भ्रमोऽन्तकालेऽपि स्मरतां तत्पदाम्बुजम् तावत् कलिर्न प्रभवेत् प्रविष्टोऽपीह सर्वतः यावदीशो महानुर्व्याम् अभिमन्यव एकराट् यस्मिन्नहनियर्ह्येव भगवानुत्ससर्जगाम् तदैवेहानुवृत्तोऽसौ अधर्मप्रभवः कलिः नानुद्वेष्टि कलिं सम्राट् सारङ्ग इव सारभोक् कुशलान्याशु सिद्ध्यन्ति नेतराणि कृतानि यत् किं नु बालेषु शूरेण कलिना धीरभीरुणा अप्रमत्तः प्रमत्तेषु यो वृको नृषु वर्तते उपवर्णितम् एतद्वः पुण्यं पारीक्षितं मया वासुदेवकथोपेतम् आख्यानं यदपृच्छथ याः कथाः भगवतः कथनीयोरुकर्मणः गुणकर्माश्रयाः पुंभिः संसेव्यास्ता बुभुषुभिः ऋषयः ऊचुः सूतजीवसमाः सौम्य शाश्वतीर्विशदं यशः यस्त्वं शंससि कृष्णस्य मर्त्यानाममृतं हिनः कर्मण्यस्मिन्नाश्वासे धूमधूम्रात्मनां भवान् आपाययति गोविन्दपादपद्मासवं मधु तुलयामलवेनापि न स्वर्गं न पुनर्भवं भगवत्सङ्गिसङ्गस्य मर्त्यानां किमुतास्तिशः को नाम तृप्येत् रसवित्कथायां महत्तमैकान्तपरायणस्य नान्तं गुणानामगुणस्य जग्मुर्योगेश्वराये भवभात्ममुख्याः तन्नो भवान् वै भगवत्प्रधानो महत्तमैकान्तपरायणस्य हरेरुदारं चरितं विशुद्धं शुश्रूषतां नो वितनोतु विद्वन् स वै महाभागवतः परीक्षेत् येनापवर्गाख्यमतः प्रबुद्धिः ज्ञानेन वैयासकिशब्दितेन भेजे खगेन्द्रध्वजपादमूलं तन्नः परं पुण्यमसंवृतार्थम् आख्यानमद्यत्पुदयोगनिष्ठम् आख्याह्यनन्ताचरितोपपन्नं पारीक्षितं भागवताभिरामं सूत उवाच अहो वयं जन्मभृतोऽध्यहास्म
वृद्धानुवृत्त्यापि विलोमजाताः दौष्कुल्यमाधिं विधुनोति शीघ्रं महत्तमानामभिधानयोगः कुतः पुनर्गृणतो नाम तस्य महत्तमैकान्तपरायणस्य योऽनन्दशक्तिर्भगवान् अनन्तो महद्गुणद्वाद्यमनन्तमाहुः एतावतालं ननुशूचितेन गुणैरसाम्यानदिशायनस्य हित्वेतरान् प्रार्थयतो विभूतिर्यस्याङ्घ्रिरेणुं जुषते न भीप्सोः अथापि यत्पादनखावसृष्टं जघद्विरिञ्चोपहृतार्हणाम्भः शेषं पुनाद्यन्यतमो मुकुन्दात् को नाम लोके भगवत्पदार्थः यत्राणुरक्ताः सहसैव धीराः व्यपोह्य देहादिषु सङ्गमूढं व्रजन्ति तत्पारमहंस्यमन्त्यं यस्मिन्न हिंसोपशमस्वधर्मः अहं हि पृष्ठोर्यमनो भवद्भिः आचक्ष आत्मावगमोऽत्र यावान् नभः पतन्त्यात्मसमं पतत्रिणस्तथा समं विष्णुगतिं विपश्चितः एकदा धनुरुद्यम्य विचरन् मृगयां वने मृगाननुगतश्रान्तः क्षुधितस्तृषितो भृशं जलाशयमचक्षानः प्रविशेष तमाश्रमं ददर्श मुनिमासीनं शान्तं मीलितलोचनं प्रतिरुद्धेन्द्रियप्राणं मनोबुद्धिमुपारतं स्थानत्रयात् परं प्राप्तं ब्रह्मभूतमविक्रियम् विप्रकीर्णजडाच्छन्नं रौरवेनाजिनेन च विशुष्यत्तालुरुदगं तथा भूतमयाचत अलब्धद्रुणभूम्यातिः असम्प्राप्तार्घ्यसूनृतः अवज्ञातमिवात्मानं मन्यमानश्चुकोपः अभूतः पूर्वसहसा सुदृढ्भ्यामत्थितात्मनः ब्राह्मणं प्रत्यभूत् ब्रह्मन्मत्सरो मन्युरेव च स तु ब्रह्मऋषेरंसे गता सुमुरगं वृषा विनिर्गच्छन् धनुष्कोट्या निधाय पुरमागमत् एष किं निभृताशेषकर्णो मीलिते क्षणः मृषा समाधिराहोस्वित् किं नु स्यात्क्षत्रबन्धुभिः तस्य पुत्रोऽतितेजस्वी विहरन् बालकोर्भकैः राज्ञाघं प्रापितं तातं श्रुत्वा तत्रेदमब्रवीत् अहो अधर्मः पालानां पीव्नां बलिभुजाम् इव स्वामिन्यगं यत्तासानां द्वारपानां शुनामिव ब्राह्मणैः क्षत्रबन्धुर्हि द्वारपालो निरूपितः स कथं तद्गृहे द्वास्थः सभाण्डं भोक्तुमर्हति कृष्णे गते भगवति शास्त्रयुत्पथगामिनां तद्भिन्नसेतुनद्याहं चास्मि पश्यत मे बलम् इत्युक्त्वा रोषतां राक्षो वयस्यान् ऋषिबालकः कौशिक्याप उपस्पृश्य वाग्वज्रं विससर्जः इति लङ्घितमर्यादं दक्षकः सप्तमे हनि
दंश्यति स्म कुलाङ्गारं चोदितो मे तददृहम् ततोऽभ्येत्याश्रमं बालो गले सर्पकलेवरं पितरं वीक्ष्य दुःखार्तो मुक्तकण्ठोरुरोदः स वा आङ्गीरसो ब्रह्मन् श्रुत्वा सुतविलापनम् उन्मील्य शनकैर्नेत्रे दृष्ट्वा स्वांसे मृतोरगं वित्सृज्य पुत्रं पप्रच्छ वत्सहस्माधिरोदिषि केन वा ते अपकृतम् इत्युक्तः सन्न्यवेदयत् निशम्य सप्तमददर्हं नरेन्द्रं सब्राह्मणो नात्मजमभ्यनन्दत् अहो बदांहो महदज्ञते कृतम् अल्पीयसिद्रोहवुरुर्दमो धृतः न वै नृभिर्नरदेवं पराख्यं सम्मातुमर्हस्य विपक्वबुद्धे यत्तेजसा दुर्विषहेण गुप्ता विन्दन्ति भद्राण्यकुतो भयाः प्रजाः अलक्ष्यमाने नरदेव नाम्नि रथाङ्गपाण वयमङ्गलोकः तथा हि सौरप्रचुरो विनङ्क्ष्यति अरक्ष्यमाणो विवरोधवत्क्षणात् तदध्यनः पापमुपैत्यनन्वयं यन्नष्टनाथस्य वशोर्विलुम्पकात् परस्परं घ्नन्ति शपन्ति वृञ्जते पशून् स्त्रियोऽर्थान् पुरुदस्य वो जनाः तथार्यधर्मश्च विलीयते नृणां वर्णाश्रमाचारयुतस्त्रयीमयः ततोऽथ कामाभिनिवेशितात्मनां शूनां कपीनामिव वर्णसङ्गरः धर्मपालो नरपतिः स तु सम्राट् बृहच्रवाः साक्षान्महाभागवतो राजर्षिर्हयमेधयाट् शूद्रश्रमयुतो दीनो नैवास्मच्छापमर्हति अपापेषु स्वभृत्येषु बालेनापक्वबुद्धिना पापं कृतं तद्भगवान् सर्वात्मा क्षन्तुमर्हति तिरस्कृता विप्रलब्धा शब्दा क्षिप्ता हता अपि नास्य तत्प्रतिकुर्वन्ति तद्भक्ताः प्रभवोऽपि इति पुत्रकृतागेन सोऽनुतप्तो महामुनिः स्वयं विप्रकृतो राज्ञा नैवागं तदचिन्तयत् प्रायशः साधवो लोके परैर्द्वन्द्वेषु योजिताः न व्यथन्ति न हृष्यन्ति यत आत्मा गुणाश्रयः ते श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे विप्रशापोपलम्बनं नाम 18 हरे नमः हरे नमः हरे नमः।